मम वक्त्रे सरस्वती तिष्ठतु। ॐ आवरणयोरहर्निशम् अन्तरभूमौ प्रकाशालिन्याम् आसीनमम्बुजासनम् अभिनवसिन्दूरगौरमहमीडे वरुणस्य तस्य मारुतं योजनतो विपुलगोपुरद्वारः सालोनानारत्नैः सङ्घटिताङ्गकृशिष्टमदभीष्टम् अन्तरकक्ष्यामनयोः अरविरलशोभापि चण्डिलो देशां माणिक्यमण्डपाख्यां महतीमधिः हृदयमनिशमा कलये तत्र स्थितं प्रसन्नं तरुणतमालप्रवालकिरणाभं कण्णावलम्बिकुण्डलं कन्दलिताभिषु कवचितकपोलम् शोणाधरं शुचिस्मितं एणाङ्कवदनमेधमानकृपं मुग्धेन मदविशेषकं मुद्रितनिखिलेन्दुरेकाकिरुचिरम् नालीकदलसहोदरं नयनाञ्चलघटितमनसि चाकूतं कमलाकटिनपयोधरं कस्तूरीघुसृणपङ्किलोरस्कम् चाम्पेयगन्धिकैश्यं शम्पासब्रह्मचारिकौशेयं श्रीवत्सकौस्तभधरं श्रितजनरक्षाधुरीण चरणाब्जम् कम्बुसुदर्शनविलस करपद्मं कण्ठलोलवनमालं मुचुकुन्दमोक्षफलदं मुकुन्दमानन्दकन्दमवलम्बे तत्वरणोत्तरभागे तारापतिबिम्बचुम्बि निजशृङ्गः विविधमणिगणघटितो वितरतु सालो विनिर्मलां धिषणां प्राकाराद्वितयान्तरं कक्ष्यां पृथुरत् निखर संकीर्णां नमतसहस्रस्तम्भकं मण्डपनाम्नाति विश्रुतां भुवनि प्रणमस्तत्र भवानी सहचरमीशानमिन्दु कण्ठधरम् शृङ्गारनायिका मनुः शीलनवाजोऽपि भृङ्गिनन्दिमुखां हरिः ॐ।